गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः। देवस्य त्वा सवितुः पसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव त्रामिहां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक। गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः। देवस्य त्वा सवितुः पसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव त्रामिहां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक। गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः। देवस्य त्वा सवितुः पसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव त्रामिहां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक। गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः। देवस्य त्वा सवितुः पसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव त्रामिहां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक। गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः। देवस्य त्वा सवितुः पसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव त्रामिहां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक।
गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः। देवस्य त्वा सवितुः पसवेश्विनुर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव त्रामिहां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक। गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः। देवस्य त्वा सवितुः पसवेश्विनुर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव त्रामिहां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक। गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः। देवस्य त्वा सवितुः पसवेश्विनुर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव त्रामिहां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक। गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः। देवस्य त्वा सवितुः पसवेश्विनुर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव त्रामिहां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक। गणेशः प्रतिगृह्णोतु गणेशोपै ददाति च गणेशः तारको भाभ्यां गणेशाय नमो नमः। देवस्य त्वा सवितुः पसवेश्विनुर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्माणां पापात्मा पापसम्भव त्रामिहां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष विनायक।
గణేశః ప్రతిగృహ్ణోతు గణేశోపై దదాతి చ గణేశః తారకో భాభ్యాం గణేశాయ నమో నమః. దేవస్య త్వా సవితుః పసవేష్వినోర్బాహుభ్యాం పూష్ణో హస్తాభ్యామాదదే. యాని కాని చ పాపాని జన్మాంతరకృతాని చ తాని తాని ప్రణశ్యంతి ప్రదక్షిణ పదే పదే. పాపోహం పాపకర్మాణం పాపాత్మా పాపసంభవ త్రామిహాం కృపయా దేవ శరణాగత వత్సల. అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్యభావేన రక్ష రక్ష వినాయక. ఓం నమో విఘ్నరాజాయ సర్వసౌఖ్యప్రదాయినే దుష్టారిష్టవినాశాయ పరాయ పరమాత్మనే. లంబోదరం మహావీర్యం నాగయజ్ఞోపశోభితం అర్ధచంద్రాధరం దేవం విఘ్నవ్యూహవినాశనం. ఓం హ్రాం హ్రీం హ్రూం ఐరోం హ్రూం హ్రః హేరంబాయ నమో నమః. స్వసిద్ధి ప్రదోసి త్వం సిద్ధిబుద్ధి ప్రదో భవ చింతితార్థప్రదత్యం హాయ్ సతతం మోదకప్రియ సింధూరారుణవశ్చ పూజితో వరదాయక. ఓం నమో విఘ్నరాజాయ సర్వసౌఖ్యప్రదాయినే దుష్టారిష్టవినాశాయ పరాయ పరమాత్మనే. లంబోదరం మహావీర్యం నాగయజ్ఞోపశోభితం అర్ధచంద్రాధరం దేవం విఘ్నవ్యూహవినాశనం. ఓం హ్రాం హ్రీం హ్రూం ఐరోం హ్రూం హ్రః హేరంబాయ నమో నమః. స్వసిద్ధి ప్రదోసి త్వం సిద్ధిబుద్ధి ప్రదో భవ చింతితార్థప్రదత్యం హాయ్ సతతం మోదకప్రియ సింధూరారుణవశ్చ పూజితో వరదాయక. ఓం నమో విఘ్నరాజాయ సర్వసౌఖ్యప్రదాయినే దుష్టారిష్టవినాశాయ పరాయ పరమాత్మనే.
नागयज्ञोपशोभितम् अर्धचन्द्राधरं देवं विघ्नव्यूहाविनाशनम् ॐ ह्रां ह्रीं ह्रूं ऐरों ह्रूं ह्रः हेरम्बाय नमो नमः। स्वसिद्धिप्रदोषि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदत्यं हाय सततं मोदकप्रिया सिन्धूरारुणवश्च पूजितो वरदायक। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्यं देहं च गेहं च स्वयं लक्ष्मीर्नमुञ्च। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे। गजाननं भूतगणाधिसेवितम् कपिध्वम्बुफलचारुभक्षणम् उमासुतं शोकविनाशकारकम् नमामि विघ्नेश्वर पादपङ्कजम्। सजयति सिन्धूरवदनो देवो यत्पादपङ्कजस्मरणम् वासरमणिरिन तमसां राशीन्नाशयति विघ्ननाम्। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः। धूमकेतुर्गणाध्यक्षो फालचन्द्रो गजाननः वक्रतुण्ड शूर्पकर्णो हेरम्बः स्कन्दपूर्वजः। षोडशैतानि नामानि यः पठेच्चनुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तदा सङ्ग्रामे सङ्कटै चैव विघ्नस्तस्य न जायते। विघ्नध्वान्ता निवारणैक तरणिर्विघ्नाटवी ह्यववा। द्विघ्नव्यालकुलस्य मत्तगरुडो विघ्नेव पञ्चाननः। विघ्ने तुंगा गिरिप्रभेदना सविर्विघ्नाब्धिकुम्भोद्भवो। विघ्नाघौघ घनप्रचण्ड पवनो विघ्नेश्वरः पातु माम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं
प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे। गजाननं भूतगणाधिसेवितम् कपिध्वम्बुफलचारुभक्षणम् उमासुतं शोकविनाशकारकम् नमामि विघ्नेश्वर पादपङ्कजम्। सजयति सिन्धूरवदनो देवो यत्पादपङ्कजस्मरणम् वासरमणिरिन तमसां राशीन्नाशयति विघ्ननाम्। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः। धूमकेतुर्गणाध्यक्षो फालचन्द्रो गजाननः वक्रतुण्ड शूर्पकर्णो हेरम्बः स्कन्दपूर्वजः। षोडशैतानि नामानि यः पठेच्चनुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटै चैव विघ्नस्तस्य न जायते। विघ्नध्वान्ता निवारणैक तारणिर्विघ्नाटवीह्यववा। द्विघ्नव्यालकुलस्य मत्तगरुडो विघ्नेव पञ्चाननः। विघ्ने तुंगा गिरिप्रभेदना सविर्विघ्नाब्धिकुम्भोद्भवो। विघ्नाघौघ घन प्रचंड पवनो विघ्नेश्वरः पातु माम्। इति श्री गणपति वंदनम्। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। श्री महागणाधिपतये नमो नमः। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। श्री महागणाधिपतये नमो नमः। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। श्री महागणाधिपतये नमो नमः। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। श्री महागणाधिपतये नमो नमः। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। श्री महागणाधिपतये नमो नमः। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। श्री महागणाधिपतये नमो नमः। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे
वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः।
ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः ॐ श्रीं ह्रीं क्लीं ग्लौं गं
गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा श्रीमहागणाधिपतये नमो नमः।